विश्वाकारं गगनसदृशं मेघवर्णं सुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयहासं श्रीवत्साङ्गं कौस्तुभोत्थासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं पुनीयात् हरिनलिन गदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिः विदसुरनिलकाङ्कपाणिरक्षोभ्य इति नेत्रं त्रिसामस्सामगस्सामेति कवचम् आनन्दः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सर्वेश्वर सिद्धा सिद्धि सर्वादिरच्युतः वृषा कपिरपेयात्मा सर्वयोग विनिसृतः वसुर्वसुमना सच्च समाताकृतिः रुद्रो कौशिरा बभ्रो विश्वयोनि शुचिस्रवाः अमृत शाश्वतस्ताश्रये हरिः ओम् विश्वं विष्णुर्वशक्तारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः विद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदविद्कविः लोकाचक्षुराधरो धनुर्वेदो दण्डो दमीतादमः अपराजितः सर्वसेव सिंहासनोपरि आसीनमम्बुदस्यामम् आयताक्षम् अलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितम्